इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। सम्प्रति राष्ट्रपतेः अभिभाषणानन्तरं प्रधानमन्त्री नरेन्द्र मोदी धन्यवादप्रस्तावस्य उपरि उक्तवान् यत् भारतस्य अर्थजगति प्रगतिः द्रुततायाः परिमापश्च संसारेण प्रशस्यते। अद्य वित्तमन्त्रिणा निर्मला सीतारामनेन उक्तं यत् केषाञ्चन राज्यानां करविक्षेपविषये सर्वकारः किमपि कर्तुं न प्रभवति, यतोहि एतत् सर्वथा वित्तायोगस्य अनुशंसायाः आधारेण भवति। झारखण्डराज्ये चम्पई सोरेनस्य नेतृत्वयुतेन जेएमएम कांग्रेस इत्यनयोः गठबन्धनसर्वकारेण अद्य विधानसभायां विश्वासमतम् अभिप्राप्तम्। निर्वाचनसम्बद्धेषु केषुचिदपि कार्येषु बालानाम् उपयोगविषये निर्वाचनायोगेन कठोर दिङ्निर्देशाः प्रसारिताः सन्ति। ग्रैमी पुरस्कारः इत्यस्मिन् भारतं प्रभासते। प्रख्यातयोः भारतीयसङ्गीतज्ञयोः शङ्कर महादेवन जाकिर हुसेन इत्यनयोः गीतसङ्गीतसमूहेन शक्ति इत्याख्येन अद्य ख्यातिलब्धः पुरस्कारः दिस् मोमेण्ट् इत्यस्मै सङ्गीतरचनायै विजितः। अपि च क्रिकेट निकषस्पर्धायां विशाखापत्तनम नगरे द्वितीयपर्याये भारतेन इंग्लैंड देशं विरुध्य 86 धावनाङ्कैः पराजितम्। अथ वार्ताः विस्तरेण। अद्य प्रधानमन्त्री लोकसभायां राष्ट्रपति सम्बोधनमभिलक्ष्य धन्यवादप्रस्तावं प्रददाति। संसदः द्वयोः सदनयोः राष्ट्रपति द्रौपदी मुर्मू इत्यस्याः सम्बोधनस्योपरि धन्यवाद प्रस्तावे लोकसभायां पुनः चर्चा समारब्धा। अद्य सायंकाले प्रधानमन्त्री नरेन्द्र मोदी धन्यवाद प्रस्तावमभिलक्ष्य प्रतिक्रियां प्रददाति। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारतस्य अर्थजगति प्रगतिः द्रुतता परिमापश्च संसारेण प्रशस्यते। चर्चायां भागं गृहीत्वा शिवसेनायाः श्रीरंग अप्पा वराने सर्वकारस्य अनेकासाम् उपलब्धीनाम् उल्लेखं कृतवान्। लोकसभायां राज्यसभायां च आरक्षणसहितं महिला कल्याणकारीणां सर्वकारीययोजनानां सः प्रशंसाम् अकरोत्। शिवसेना सांसदः प्रधानमन्त्री नरेन्द्र मोदी शासनस्य विगत 10 वर्षेषु जनधन योजना, आयुष्मान भारत, प्रधानमन्त्री गरीब कल्याण अन्न योजना, किसान सम्मान निधिः इत्यादीनां जनकल्याणकारी योजनानाम् अपि उल्लेखं कृतवान्। राज्यसभया संसदः उभयोः सदनयोः संयुक्तोपवेशने राष्ट्रपतेः अभिभाषणे धन्यवादप्रस्तावानन्तरं चर्चा पुनः समारब्धा। चर्चायां भागं गृह्णन् बीजेडी दलस्य प्रशान्त नन्दाः उक्तवान् यत् प्रत्येकं जनः कोविड-19 महामार्याः सम्प्रत्यपि प्रभावितो वर्तते। सहैव अग्रे सरणाय प्रयासमपि करोति। राष्ट्रपतिः महामार्याः अस्याः अनन्तरं जातायाः प्रगतेः विषये चर्चां विहितवती। तेनोक्तं यत् संरचनागत प्रगतिः अपि संवर्धिता अस्ति, परञ्च न्यूनता अधुनापि अस्ति। YSRCP इत्यस्य दलस्य बी विजयसाई रेड्डी प्रावोचत् यत् राष्ट्रपतेः अभिभाषणं महत्वपूर्णम् आसीत्, यतोहि अनेन अभिभाषणेन कांग्रेस दलीय शासने संजातं कुशासनं प्रकाशितमिति। अद्य सर्वकारेण स्पष्टीकृतं यत् केषाञ्चन राज्यानां करविक्षेपविषये सर्वकारः किमपि कर्तुं न प्रभवति, यतोहि एतत् सर्वथा वित्तायोगस्य अनुशंसायाः आधारेण भवति। वित्तमन्त्री निर्मला सीतारामणः अवदत् यत् अस्मिन् विषये केन्द्रस्य न किमपि अधिकारः अस्ति, न हि किमपि भूमिका भवति च। कानिचन राज्यानि विरुध्य भेदभावः राजनैतिकप्रेरितः अस्तीति कांग्रेस नेतुः अधीर रंजन चौधरी इत्यस्य आरोपविषये सा प्रश्नकाले लोकसभायां पूरकप्रश्नानाम् उत्तरं ददाति स्म। चौधरिणा आरोपः कृतः यत् कर्णाटकसहित अन्येषु भाजपेतरदलशासितराज्येषु करहस्तान्तरणेषु न्यूनतां कृत्वा केन्द्रसर्वकारेण अन्यायः कृतः इति। श्रीमती सीतारामणः करहस्तान्तरणव्यवस्था सम्यक् कार्यं करोतीति उक्तवती। वित्तायोगस्य अनुशंसासु हस्तक्षेपः अनैतिकव्यवहारः अस्तीति सा अवदत्। श्रीमती सीतारामणः अवदत् यत् आयोगः विभिन्नैः हितधारकैः सह परामर्शं कृत्वा
स्वकीयाम् अनुशंसां करोतीति। झारखंड राज्ये चंपई सोरेनस्य नेतृत्वयुतेन जेएमएम कांग्रेस इत्यनयोः गठबंधन सर्वकारेण अद्य विधानसभायां विश्वासमतं सम्प्राप्तम्। शासनारूढ़ गठबंधनेन 81 सदस्ययुते सदने एकं मनोनीतं सदस्यं समेत्य 47 मतानि प्राप्तानि। विपक्षी दलस्य एनडीए इत्यस्य गठबंधनेन केवलं 29 मतानि एव सम्प्राप्तानि। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तंत्रांशे अपि उपलब्धो भविष्यति। निर्वाचन सम्बद्धेषु केषुचिदपि कार्येषु बालानाम् उपयोग विषये निर्वाचनायोगेन कठोर दिङ्निर्देशाः प्रसारिताः सन्ति। आयोगेन उक्तं यत् राजनैतिकदलेभ्यः निर्देशोऽस्ति यत् तानि भित्तिफलक संश्लेषणे, पुस्तिका प्रसारे, प्रचार सभायाम् उपस्थितिसहितं केनापि रूपेण निर्वाचन प्रचारे बालकानाम् उपयोगः न भवेदिति निश्चयं कुर्वन्त्विति। आयोगेन बालानाम् उपयोगं प्रति शून्य सहिष्णुतायाः दिङ्निर्देशाः प्रसारिताः सन्ति। तत्र उक्तमस्ति यत् राजनैतिकनेतारः अभ्यर्थिनश्च बालकं बाहुयुग्मे धारयितुं, बालकं वाहनेन वोढुं वा सभासु च कथमपि प्रचारकार्यक्रमेषु बालानाम् उपयोगः कर्तुं च वारिताः सन्तीति। राष्ट्रपतिपदासीनया द्रौपदी मुर्मू इत्यनया अधिकारिणः सम्बोधिताः यत् ते प्रौद्योगिक्याः विवेकतया उपयोगं कृत्वा शासनपद्धतिं नागरिककेन्द्रितं पारदर्शितं च कुर्वन्त्विति। राष्ट्रपतिना अद्य राष्ट्रपतिभवने भारतीय नागरिक लेखासेवायाः, भारतीय रक्षा लेखासेवायाः, भारतीय प्रेस्य दूरसञ्चारस्य वित्तलेखासेवयोश्च प्रशिक्षु अधिकारिणः सम्बोधयन्त्या वार्तेयं कथिता। प्रधानमन्त्रिणा अभिव्यक्तं यत् राष्ट्रस्य महिलाशक्तिः विकसितभारतस्य संकल्पे स्वीय बहुमूल्यानि योगदानानि सक्रियतया ददति। श्रीमोदिना भणितं यत् प्रशासनं महिला नेतृत्वस्य विकासाय प्रतिबद्धमस्तीति। एकस्मिन् सामाजिक सन्देशपटले श्रीमोदी राष्ट्रीय दैनिकवार्तापत्रे महिला बाल विकास मन्त्रिणः स्मृति ईरान्याः प्रकाशितस्य लेखस्य समुल्लेखं कृतवान्। वरिष्ठः भारतीय प्रशासनिक सेवाधिकारी संजय जाजू अद्य नवदिल्ल्यां सूचना प्रसारण मन्त्रालयस्य सचिवपदं गृहीतवान्। असौ अपूर्व चन्द्रा इत्यस्य पदभारं गृह्णाति, यो हि स्वास्थ्य परिवार कल्याण मन्त्रालयेपि सचिवपदे कार्यरतः अस्ति। पाकिस्ताने वायव्य प्रान्तस्य पुलिस स्थानके अद्य प्रभातपूर्वम् आतङ्कवादिनः आक्रमणे न्यूनातिन्यूनं 10 आरक्षिणः मृताः, 6 च घातिताः। सप्ताहेस्मिन् सामान्य निर्वाचनात् पूर्वं हिंसायाः वृद्धित्वात् घटनेषा अभवत् इत्युच्यते। उग्रवादिनः स्नाइपर इत्यस्त्रेण पुलिस स्थानके आक्रमणं कृतवन्तः। प्रख्यातयोः भारतीय संगीतज्ञयोः शंकर महादेवन, जाकिर हुसैन इत्यनयोः गीत संगीत समूहेन शक्ति इत्याख्येन अद्य ख्यातिलब्धः ग्रैमी पुरस्कारः विजितः। उभौ कलाकारौ पुरस्कारं स्वीय अद्यतनीयाय गीताय दिस मोमेंट्स इत्यस्मै श्रेष्ठ वैश्विक संगीत गीतवर्गे विजितवन्तौ। दिस मोमेंट इति एतद् गीतं विगतवर्षे जून मासे प्रसारितमासीत्। एतस्मिन् गीते जॉन मैक्लॉग्लिन, जाकिर हुसैन, शंकर महादेवन, वी सेल्वा गणेश, गणेश राजगोपालन इत्येतेषाम् 8 गीतानि समाविष्टानि सन्ति। अत्रान्तरे जाकिर हुसैनेन बेला फ्लेक, एडगर मेयर, राकेश चौरसिया इत्यस्मै सह पश्तो भाषायां स्वीय योगदानाय श्रेष्ठ ग्लोबल म्यूजिक परफॉर्मेंस वर्गेपि ग्रैमी पुरस्कारः विजितः। प्रधानमन्त्रिणा च एते सर्वेपि वर्धापिताः। क्रिकेट निकष स्पर्धायां विशाखापत्तनम नगरे द्वितीय पर्याये भारतेन इंग्लैंड देशं विरुध्य 96 धावनाङ्कैः पराजितम्। इति वार्ताः।